माणिक्यशकलाबद्ध मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकार नयनत्रयसुन्दरी। कल्पिताश्च महाराग पद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्त रत्नकङ्कणशोभिता। मणिमुक्तासरापार लसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितत प्रभाजाललसत्करा। कञ्जुकी गुम्बितापार नानारत्नतदिद्युतिः मल्लिका मोदितं मिल्ल मल्लिकालिसरावृता। सुवृत्तनिबिडोत्तुङ्ग कुचबारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहू चतुश्चया। सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यदारा सर्वस्वा निर्व्याज करुणामयी। निज सल्लाप माधुर्य विनिर्भत्सित कच्छबी कोटि कोटि रवीन्दूनां कान्तिं या बिभ्रती परा। नानासखीभिर्दासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात् परिवेष्टिता। इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तथा पुष्टिर्कीर्तिः कान्तिक्षमादयाम्। बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैव्याव्यजिता च पराजिता। नित्या विलासिनी दोग्ध्री त्वगो मङ्गलानवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकाम्। यस्यास्तु पार्श्वभागेस्थो निदीतौ शङ्खपद्मकौ नवरत्नवहा नद्यस्तथा वै काञ्चनस्रवाः। सप्तधातुवहा नद्यो निधिभ्यां तु विनिर्गताः सुधा सिन्ध्वन्दगामिन्यस्ता सर्वा नृपसत्तम। सा देवी भुवनेशानी तद्वामाङ्गे विराजते सर्वेशत्वं महेशस्य यत्सङ्गादेव नान्यता। चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिप सहस्रयोजनायामं महान्तस्तत्प्रचक्षते। तदुत्तरे महाशाला पूर्वस्माद्विगुणा स्मृताः अन्तरिक्षगतं द्वेतन्निराधारं विराजते। सङ्कोसश्च विकासश्च जायतेऽस्य निरन्तरं पटवत्कार्यवशतः प्रलये सर्जने तदा। शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी। ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च। श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः। ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दिदिकुल्या मधुस्रवाः। स्यन्दन्ति सरितः सर्वास्तदा मृदवहा पराः द्राक्षारसवहा काश्चिज्जम्बूरसवहा पराः। आम्रेक्षूरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा वाप्यः कूपास्तथैव च। यदेश्च पानबलदान्यूनं किञ्चिदस्ति हि न रोगफलितं वापि जरा वापि कदाचन। न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः सस्त्रीका सहस्रादित्यवर्चसः।